नमस्कार मित्राणि शुभसन्ध्या। OSST इति 21 वर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते अद्यतनसत्रम् अत्यन्तं महत्त्वपूर्णं भवति। सत्रेऽस्मिन् वयं चर्चां कुर्मः माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं पुनश्च उद्देश्यानां सम्पर्के। पुनश्च जानीमः संस्कृतविश्वविद्यालयः पुनश्च संस्कृत एकाडेमी विषये। तर्हि प्रारम्भं कुर्मः अद्यतनसत्रं। पुनश्च वक्तुम् इच्छामि ये खलु संस्कृत OSST निमित्तं सिद्धतां कुर्वन्ति येषां वैकल्पिकविषयः संस्कृतम् अस्ति ते प्रतिदिनं सायङ्काले अस्माकं यूट्यूब् तः कक्षां कर्तुम् अर्हन्ति। पुनश्च टेलिग्राम समूहे यदि भवन्तः सन्ति ते टेलिग्राम तः अपि भवन्तः OSST सम्बन्धि ये केपि PDF सन्ति तदपि भवन्तः ततः प्राप्तुम् अर्हन्ति। यदि भवन्तः सीटेट् निमित्तं यदि सिद्धतां कुर्वन्ति तर्हि इतः भवन्तः भाषासम्बन्धीय पत्रद्वयं संस्कृतं पुनश्च ओडिया भाषां भवन्तः अत्र पठितुम् अर्हन्ति। सायङ्काले एव कक्षा चलति। पुनश्च EVS पुनश्च SST सम्बन्धीय वीडियो भवन्तः इतः प्राप्तुम् अर्हन्ति एव। कक्षा 12 अक्टोबर् तः एव चलति। पश्यन्तु भवन्तः OSST मध्ये शिक्षादानपद्धत्यां ग्रुप् A मध्ये भवति तत्र अन्विति प्रथमान्विति मध्ये संस्कृतशिक्षणम् इति 10 अङ्कानां विषयः वर्तते। पूर्वमेव वयं संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं महत्त्वं च विषये अध्ययनं कृतवन्तः। अद्य चर्चां कुर्मः माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं पुनश्च उद्देश्य सम्पर्के। माध्यमिकस्तरे इत्युक्ते किम्? अर्थात् विद्यालयस्तरसम्पर्के प्रारम्भिकसमये सामान्यज्ञानं भवतु। विद्यालयस्तरे इत्युक्ते प्रायतः ओडिशाप्रदेशे यदि पश्यामः प्रथमकक्षातः 10वी कक्षापर्यन्तं भवति विद्यालयस्तरः इति। किन्तु इदानीं किं भवति आङ्ग्लविद्यालयः अथवा OAV विद्यालये 12 कक्षा अपि तत्र विद्यालयस्तरे एव गच्छति। अतः वक्तुं पारयामः प्रथमतः 10वी कक्षापर्यन्तम् अथवा 12वी कक्षापर्यन्तं विद्यालयस्य स्तरम् एव भवति इति। तत्र प्रारम्भिकसमये माध्यमिकविद्यालयः इत्युक्ते किं भवति? 6, 7, 8 एते सर्वे एव माध्यमिकविद्यालयस्य स्तरः एव भवन्ति। प्राथमिकस्तरे इत्युक्ते प्रथमतः 5 पर्यन्तं प्राथमिकं, 6, 7, 8 माध्यमिकविद्यालये आगच्छन्ति। तदनु उच्चमाध्यमिकविद्यालयः 9, 10 एवं प्रकारेण समागच्छन्ति। अतः भवन्तः वक्तुम् अर्हन्ति इदानीं 6, 7, 8 श्रेणीकक्षा मध्ये संस्कृतस्य का स्थितिः अस्ति तस्मिन् विषये चर्चाम् एव भविष्यति। इदानीं महत्त्वात् पूर्वं सामान्यरूपेण पश्यामः उद्देश्यसम्पर्के। किम् उद्देश्यमस्ति? 6, 7, 8 कक्षायाः छात्राणां कृते संस्कृतपाठनस्य कः अभिप्रायः अस्ति, उद्देश्यं किम् अस्ति एतस्मिन् विषये सामान्यरूपेण चर्चां कुर्मः। संस्कृतभाषां प्रति अभिरुचि उत्पादनम्, अत्र भाषायाम् अभवत् किन्तु अत्र भाषां प्रति अभिरुचि उत्पादनम् अर्थात् ये केपि जनाः सन्ति अथवा ये छात्राः सन्ति तेषां संस्कृतभाषां प्रति अभिरुचि उत्पादनं। संस्कृतम् अर्थात् यथा पश्यन्तु भवन्तः कक्षासु केचन जनाः सन्ति केचन आङ्ग्लभाषां पठितुम् इच्छन्ति, केषां प्रियविषयः गणितं भवति, केषां प्रियविषयः विज्ञानं भवति। तथैव संस्कृतभाषां प्रति यदा तेषां रुचिवर्धनं भविष्यति तदा ते अग्रे अपि स्वस्य जीवनं संस्कृतेन एव सम्पादयितुं शक्नुवन्ति। परवर्तिबिन्दुः अस्ति श्लोकानां वाक्यानां च पठने स्पष्ट उच्चारणे कौशलसम्पादनं। ये छात्राः सन्ति ते यदि श्लोकम् अथवा वाक्यानां वदन्ति तेषाम् उच्चारणकाले यथा ते शुद्धरूपेण वदिष्यन्ति तदर्थम् अपि अस्माकम् एकम् उद्देश्यं भवेत्। तदर्थम् अस्माकं किं करणीयं? तस्य श्रवणकौशलं पुनश्च पठनकौशलस्य विकासम् अपि करणीयम्। संस्कृतभाषायाः सरलकठिनश्लोकानां गति यति लय पठने दक्षता उत्पादनं। यथा श्लोकाः सन्ति तथैव स्वरानुगुणं पुनश्च गति यति लयानुगुणं यथा ते पठिष्यन्ति तदर्थमपि अस्माकं दक्षतां वर्धनं करणीयम्। संस्कृतभाषायाः सरलसाहित्येन सह परिचयसम्पादनम्। अस्माकं यत् सर्वं सरलसाहित्यम् अस्ति यथा पञ्चतन्त्रं भवतु, हितोपदेशं भवतु अथवा बहूनां कवीनां लेखकानां यत् सर्वं लघुकथाः सन्ति तेषां विषये सामान्यरूपेण अपि तेषां परिचयसम्पादनं परिचयकरणीयमपि आवश्यकम् अस्ति। येन तेषां किं भवति? संस्कृतसाहित्यं प्रति रुचिः आगच्छति। यदि पञ्चतन्त्रकथां यदि श्रावयामः तर्हि अग्रे अपि ते तादृशान् कथान् पठितुमपि इच्छां करिष्यन्ति, प्रदर्शयिष्यन्ति। विभिन्नकविभिः विरचितगद्यपद्ययोः मध्ये तुलनात्मक ज्ञानं सम्पादनं यथा अस्ति अस्माकं ये कवयः सन्ति अथवा ये
लेखकाः सन्ति तेषां मध्ये तुलनां कुर्मः एव। अर्थात् कालिदासः पुनश्च भासस्य मध्ये कीदृशी भासस्य रचना कीदृशी पुनश्च कालिदासस्य रचना कीदृशी, उभयोः मध्ये तुलनां करणीयं। पुनश्च कालिदासस्य रचनाः पुनश्च उत्कलीय कश्चन कवि, उभयोः मध्ये तुलना करणीयम्। एवं सर्वं तुलना करणीयं, येन ते किं भवन्ति, किञ्चित् कम्पेरिसन्, यदा कदापि वयं छात्रयोः कम्पेर् कुर्मः तदा तेषां पठने अपि तथैव रुचिः आगच्छति। अतः कवयोः मध्ये यदा वयं कम्पेर् तथैव कुर्मः, अर्थात् कालिदास पुनश्च भञ्ज उत्कलीय कवि भञ्जकवि मध्ये यदा कम्पेर् कुर्मः तदा छात्राः तस्य महत्त्वं जानन्ति एव। आध्यात्मिकज्ञानेन साकं लौकिकज्ञानं सम्पादनं। यदस्माकम् आध्यात्मिकज्ञानम् अस्ति, आध्यात्मिकज्ञानेन सह लौकिकज्ञानम्, आध्यात्मिक अर्थात् श्रीमद्भगवद्गीता रामायणम् इत्यादि ज्ञानं प्रदानं कुर्मः, पुनश्च लौकिकज्ञानं तस्य जीवने व्यवहारं कथं करणीयं तस्य अपि ज्ञानमपि दातव्यम्। अग्रे अस्ति महत्त्वपूर्ण संस्कृतश्लोकान् गद्यखण्डान् च कण्ठस्थीकरणे प्रेरणाप्रदानं। ये सर्वम् अस्माकं महत्त्वपूर्णश्लोकाः सन्ति, गद्यखण्डाः सन्ति, तेषां कण्ठस्थीकरणम् अपि आवश्यकी अस्ति। ये सुभाषितं भवतु अथवा पद्यस्य एकस्य मङ्गलाचरणं भवतु, तान् अपि किञ्चित् वयं प्रेरणां दद्मः कण्ठस्थीकरणाय अपि। संस्कृते साहित्ये स्थितानि सरलानि वाक्यानि परिच्छेदानि च मातृभाषया अनुवादं, मातृभाषायां स्थितानि सरलानि वाक्यानि परिच्छेदानि च संस्कृतभाषायाम् अनुवादं करणं। लक्ष्यं बृहत् अस्ति, किन्तु अत्र माध्यमिकस्तरे कश्चन अंशः लघु अस्ति। अर्थात् भाविनि काले यथा शिशुः अनुवादक्षेत्रे दक्षतां प्राप्नोतु, पुस्तकानाम् अनुवादम् अपि करणे अपि सः दक्षतां यथा प्राप्नुयुः, तदर्थं किं करणीयं, संस्कृते साहित्ये स्थितानि सरलानि वाक्यानि परिच्छेदानि, ये सर्वं सरलानि वाक्यानि सन्ति अथवा परिच्छेद अर्थात् अनुच्छेदाः सन्ति, तेषां मातृभाषया अनुवादं, मातृभाषायां यानि यानि अस्माकं सरलानि वाक्यानि अथवा सरला अनुच्छेदाः सन्ति तेषामपि संस्कृतभाषायाम् अनुवादकरणम्। एतदपि अस्माकं लक्ष्यद्वयं भवेत् एव। अग्रे अस्ति कल्पनाशक्तेः सृजनात्मकशक्तेः च संवर्धनम्। अर्थात् कल्पना अर्थात् चिन्तनशक्ति, यत् चिन्तयति छात्रः तदेव स कथं सर्जनम् अर्थात् रचनां करिष्यति, वदिष्यति, तदर्थम् अपि अस्माकं प्रयासः अपि करणीयः एव। अर्थात् वयं पश्यामः छात्रः बहु चिन्तयन्ति, ते यत्किमपि चिन्तयन्ति सर्वं ते कथं परिप्रकाशयिष्यन्ति, तदर्थम् अस्माकं दक्षतायाः विकासं करणीयम्। सरलसंस्कृते भाषणस्य क्षमता सम्पादनं, सरलसंस्कृते ते यथा भाषणं दास्यन्ति तदर्थमपि अस्माकं प्रयासः करणीयः। कक्षातः पूर्वम् अथवा परम् ईशवन्दना, प्रहेलिका, भाषणस्पर्धा, भाषाक्रीडा अपि संस्कृतभाषया अवश्यम् एव करणीयाः, तेन संस्कृतं प्रति छात्राणां रुचिः स्यात्। कक्षायाः पूर्वम् अभवतु अथवा कक्षायाः परं भवतु, ईशवन्दना भवतु, प्रहेलिका भवतु, भाषास्पर्धा भवतु, भाषाक्रीडा भवतु, संस्कृतभाषायाम् एतत् सर्वम् अवश्यमेव करणीयं, येन तेषां किं भवति, छात्राणां भाषाण संस्कृतक्षेत्रे रुचि उत्पादनं भवति। एतत् सर्वम् अस्माकम् अथवा एकस्य संस्कृतशिक्षकस्य उद्देश्यम् एव भवति एव। इदानीम् उत्कलप्रदेशे अस्माकं संस्कृतशिक्षायाः स्थितिः कीदृशी अस्ति एकवारं पश्यामः। उत्कलप्रदेशे यदि संस्कृतशिक्षाविषये पश्यामः, केवलम् उत्कलः इति न, अन्यप्रान्ते अपि तथैव स्थितिः अस्ति। प्रारम्भिकसमये पश्यन्तु, प्राचीनप्रणाली पुनश्च आधुनिकप्रणाली, एवं प्रकारेण उत्कलप्रदेशे पद्धतिद्वयम् एव प्रचलति। प्राचीनप्रणाल्यां किं भवति, प्रथमातः आचार्यपर्यन्तम् एव कक्षा प्रचलति। अर्थात् प्रथम इत्युक्ते अष्टमी नवमी प्रथमा मध्ये भवति, तदनु भवति अष्टमी एव भवति प्रथमा, तदनु भवति मध्यमा आगच्छति, पूर्वमध्यमा उत्तरमध्यमा, एवं प्रकारेण नवमी दशमी कक्षा भवति। प्रायः चिन्तयामि प्रथमा षष्ठीतः भवति इति, तदनु आगच्छति पुनः उपशास्त्री अथवा प्राक्शास्त्री आगच्छति। यत् वयं +2 इति वदामः तद् उपशास्त्री अथवा प्राक्शास्त्री भवति। प्राक्शास्त्री प्रथमवर्ष द्वितीयवर्ष एवं प्रकारेण भवति +2, तदनु शास्त्री आगच्छति, पुनश्च आचार्य आगच्छति, अन्ते विद्यावारिधि इति आगच्छति। अर्थात् वक्तुं पारयामः वयं प्राचीनप्रणाल्यां किं भवति, प्रथमा मध्यमा उपशास्त्री शास्त्री एवं प्रकारेण प्रचलति इति। प्रश्नः भवितुम् अर्हति, प्राचीनप्रणाल्यां दशमी कक्षायाः नाम किं, तत्र वयं मध्यमा इति लेखितुं पारयामः।
परवर्ती समय अस्ति आधुनिक प्रणाली, आधुनिक विद्यालयेषु एव आधुनिक प्रणाली प्रचलति। सर्वकारीय नियमानुगुणं तत्र षष्ठी सप्तमी अष्टमी नवमी दशमी कक्षासु एव ते संस्कृतं पाठयन्ति, अतः तत्र संशयः नास्ति एव। आधुनिक प्रणाल्यां संस्कृत यद् षष्ठीकक्षातः अस्ति तत्र षष्ठीकक्षायाः यत् पुस्तकम् अस्ति तस्य नाम किम् अस्ति इत्युक्ते भाषाकलिका इति तस्य पुस्तकस्य नाम भवति एव। पञ्चमी कक्षायां तु नास्ति एव संस्कृतं, किन्तु षष्ठीकक्षा मध्ये संस्कृतम् अस्ति। तत्र विषयः कः अस्ति, विषयः भवति तत्र भाषाकलिका इति पुस्तकस्य नाम भवति एव। तथैव सप्तमी कक्षायाम् अपि भवति पुस्तकं भाषाकलिका द्वितीयभागः। अत्यंत महत्वपूर्ण प्रश्न, पूर्वमपि परीक्षासु आसीत् एव एतादृशः प्रश्नः। अष्टमी कक्षायाः छात्राणां कृते संस्कृतपुस्तकस्य नाम भवति भाषासौरभम् इति। इदानीं किञ्चित् पश्यामः उत्कलप्रदेशे संस्कृतस्य स्थितिविषये। प्रारम्भिकसमये उत्कलप्रदेशे ये केपि संस्कृतविश्वमहाविद्यालयः, बहवः महाविद्यालयाः आसन्। अनन्तरं ते सर्वे महाविद्यालयाः जगन्नाथविश्वविद्यालयस्य अन्तर्गते संश्लिष्टाः जाताः एव। अतः प्रारम्भिकसमये यदि पश्यामः संस्कृतस्य पीठं किमासीत् इत्युक्ते पुरीनगरम् आसीत्। पुर्यां सदाशिवपरिसरः सर्वपुरातनं भवति। तत्र 1980 तम वर्षे एव शिक्षाशास्त्री अर्थात् संस्कृतशिक्षकाणां प्रशिक्षणं प्रारम्भः तत्र अभवत् एव। परवर्ती समये 1981 तम वर्षे जगन्नाथविश्वविद्यालयस्य निर्माणः जातः। प्रायः चिन्तयामि तद्दिनम् आसीत् हेरापञ्चमी इति। पुनश्च तस्य उद्घाटनमपि निर्माणकार्यमपि तदा आरम्भं कृतवान् तदानीन्तन मुख्यमन्त्री जानकीवल्लभपट्टनायक महोदयः। परवर्ती समये 1981 तः आरभ्य 2010 पर्यन्तं संस्कृतसाहित्ये अथवा उत्कलसंस्कृतसाहित्यसंसारे तथा किमपि न अभवत्। किन्तु NCF 2005 इति आगमनात् परम् उत्कले अपि सामान्यरूपेण संस्कृतस्य परिवर्तनम् अभवत् एव। तदा 2010 तम वर्षे NCF अनुसारं ते षष्ठीकक्षातः संस्कृतम् अनिवार्यरूपेण तृतीयभाषा पुनश्च अनिवार्यरूपेण ते प्रारम्भं तत्र कृतवन्तः। चतुर्थे 2011 तम वर्षे सप्तमी कक्षातः अनिवार्य तृतीयविषयरूपेण तत्र ते प्रारम्भं कृतवन्तः। परवर्ती समये षष्ठी सप्तमी कक्षायाः छात्राणां कृते संस्कृतम् आवश्यकम् अस्ति। पुनश्च 2011 तम वर्षे एव केन्द्रसर्वकारपक्षतः सूचना आगच्छति यत् विद्यालये, अतः 2012 तम वर्षे एव एतत् सर्वस्य अपि महत्त्वं दृष्ट्वा उत्कलसर्वकारपक्षतः 2012 तम वर्षे जगन्नाथविश्वविद्यालये शिक्षाशास्त्रिविभागस्य प्रारम्भं भवति। अत्यंत महत्वपूर्ण प्रश्न एव जगन्नाथविश्वविद्यालये कदा शिक्षाशास्त्रिविभागस्य आरम्भः भवति इति। अतः एतत् सर्वमपि भवन्तः टिप्पणीपुस्तिकासु अपि स्थापयन्तु। अहमपि एतत् सर्वं नोट् रूपेण अपि टेलिग्राम् समये प्रेषयिष्यामि। यदि भवन्तः टेलिग्राम् समये न सन्ति तर्हि टेलिग्राम् समूहस्य लिङ्क् डिस्क्रिप्शन् मध्ये अस्ति, तथा भवन्तः प्रवेष्टुम् अर्हन्ति एव। परवर्ती अंशः अस्ति दृष्टवान् सर्वकारः एव यतोहि सिटी अर्थात् डीलिट् ये कुर्वन्ति ते एव तत्र उद्योगं प्राप्नुवन्ति, अर्थात् षष्ठी सप्तमी छात्राणां कृते पाठनाय। अतः 2013 तम वर्षे एव संस्कृतं शिक्षकप्रशिक्षण महाविद्यालयेषु एव तत्र स्थापयति। अत्र स्थापनस्य कारणं किम् अस्ति, NCF TE 2010 इति कारणात् अथवा 11 मम स्मरणे प्रायः न आगच्छति। तस्मात् कारणात् NCF TE अर्थात् नेशनल् करिकुलम् टीचर्स् एजुकेशन् इत्यस्य आदेशानुगुणम् इति वक्तुमपि पारयामः। नियमानुगुणमेव शिक्षकप्रशिक्षणेषु अर्थात् यत् महाविद्यालये यत्र शिक्षकाणां प्रशिक्षणं भवति तत्रापि संस्कृतविषयं ते स्थापितवन्तः। परवर्ती समये पश्यन्तु, इदानीम् अष्टमी कक्षापर्यन्तं तु नास्ति, षष्ठी सप्तमी कक्षापर्यन्तमेव संस्कृतम् अनिवार्यविषयरूपेण अस्ति। तदनु अष्टमी नवमी दशमी विद्यालयेषु वैकल्पिकविषयरूपेण एव संस्कृतं वर्तते, तृतीयभाषारूपेण। तत्र संस्कृतं पठितुम् अर्हन्ति अथवा तस्मिन् स्थाने हिन्दीभाषामपि पठितुम् अर्हन्ति। किन्तु CBSE मध्ये यदि पश्यामः केन्द्रस्तरे तर्हि षष्ठी सप्तमी अष्टमी कक्षापर्यन्तम् अनिवार्यरूपेण तृतीयभाषारूपेण ते तत्र संस्कृतं पठन्ति। एतदेकं वृत्तम् आसीत् ओडिशाप्रदेशे संस्कृतस्य का स्थितिः अथवा संस्कृतस्य इतिहाससन्दर्भे। सम्प्रति पश्यामः विभिन्न आयोगानाम् अवदानं किम् आसीत् संस्कृतस्य कृते। प्रारम्भिकसमये 1948 तम वर्षे एव विश्वविद्यालय आयोगस्य निर्माणं भवति। तस्मिन् समये अपि सर्वे उक्तवन्तः संस्कृतं विश्वविद्यालयस्तरे एकः विषयरूपेण भवतु इति। परवर्तीकाले 1952-53 तम वर्षे
मुदालियर आयोग यस्य मुख्यः डॉक्टर लक्ष्मीस्वामी मुदालियर आयोगः अर्थात् 1952-53 तमवर्षे एव सः आयोगः एव प्रतिवेदने स्वस्य वदति यत् संस्कृतं तृतीयभाषारूपेण विद्यालयस्तरे पाठनं प्रारम्भं भवतु इति। तदनु संस्कृत आयोगस्य निर्माणं भवति 1956 अथवा 57 तमवर्षे। तत्र तस्य मुख्यः आसीत् तदा सुनीता चटर्जी महोदय, यः खलु त्रिभाषासूत्रे संस्कृतं पाठयितुं स्वस्य प्रतिवेदने एव वदति। परवर्तीकाले विश्वविद्यालय अनुदान आयोग 1956 तमवर्षे, कोठारी आयोग 1964-65 तमवर्षे, पुनः एनसीएफ 2005 अत्र उल्लिखितः एव अस्ति यद् त्रिभाषासूत्रं प्रत्येकराज्यं परिपालयतु इति। त्रिभाषासूत्रे एनसीएफ मध्ये एव स्वतन्त्ररूपेण उक्तवान्। एनसीएफ विषय तत्र उपलब्धः अस्ति एव ऐ बटन् मध्ये, ततः भवन्तः द्रष्टुम् अर्हन्ति एव। तत्र त्रिभाषासूत्रमध्ये प्रथमभाषा मातृभाषा, द्वितीयभाषा इंग्रजी अथवा अन्य भारतीय भाषा, पुनश्च तृतीयभाषा अपि तथैव अन्य भारतीय भाषा भवतु इति तस्य तत्र उल्लिखितः आसीत्। यस्मात् कारणात् एव उत्कलप्रदेशे परवर्तीकाले संस्कृतं तृतीयभाषारूपेण पाठितवन्तः। अत्र सामान्यरूपेण आरईटी अभवत्, किन्तु अत्र शॉर्ट्मेक भवति आरटीई 2009, यस्य प्रणयनं भारतवर्षे 2010 तमवर्षे भवति। अतः आरटीई मध्ये अपि विद्यालयस्तरे संस्कृतं पाठनविषये तु उल्लिखितः नास्ति, त्रिभाषासूत्रविषये अपि तथैव उल्लिखितः नास्ति, किन्तु अनिवार्यशिक्षाविषये तत्र उल्लिखितः अस्ति। पुनश्च द्वितीय संस्कृत आयोगस्य एव निर्माणं भवति 2014-15 तमवर्षे। तत्र मुख्यः आसीत् एव सत्यवत्र शास्त्री महोदयः एव। एतत् सामान्यरूपेण संस्कृत आयोगानां विषये एव वर्णितः आसीत्। इदानीं प्रथम संस्कृत आयोगः कश्चन अत्यन्तं मुख्यः आयोगः भवति। एतस्मिन् विषये सामान्य चर्चां कुर्मः। प्रथम संस्कृत आयोगस्य निर्माणं 1956-57 तमे वर्षे भवति। एतस्य मुख्यं तदा आसीत् अध्यक्षः सुनीति कुमार चटर्जी महोदय, कोलकातातः। आयोगे 9 सदस्याः तस्मिन् काले आसन्। अयम् आयोगः 10 अध्यात्मक कश्चन पत्रमेव सर्वकारस्य कृते प्रददाति। तत्र ते माध्यमिकस्तरे संस्कृतशिक्षा विषये तृतीय अध्याये उल्लिखितः करोति एव, अर्थात् तदनन्तरमेव माध्यमिकस्तरे संस्कृतशिक्षायाः आरम्भः एव भवति। एतदेव आसीत् संस्कृत आयोगस्य कश्चन लघु अंशः एव। शिक्षा आयोगानां संस्कृतक्षेत्रे योगदानं सम्पर्के सामान्यं चर्चां कुर्मः। राधाकृष्ण आयोगः 1948-49 तमवर्षे एव निर्माणं भवति। अर्थात् यद् वयं विश्वविद्यालय आयोगः इति वदामः, तत्रापि विश्वविद्यालयस्तरे पाठनविषये उल्लिखितः अस्ति। माध्यमिकशिक्षा आयोगः 1952-53 तमवर्षे एव निर्माणं भवति, यस्य मुख्यः डॉक्टर लक्ष्मीस्वामी मुदालियर एव आसीत्। सः अपि तत्र संस्कृतभाषा शिक्षणसन्दर्भे अपि उल्लेखं करोति। परवर्तीकाले कोठारी आयोगः आगच्छति 1964-66 तमवर्षे एव। DS कोठारी महोदय तस्य अध्यक्षः आसन्। तत्रापि त्रिभाषासूत्रं पुनश्च संस्कृतविषये अपि उल्लिखितः भवति। किन्तु प्रकृतपक्षे ओडिशाप्रदेशे 2010 तः अर्थात् एनसीएफ आगमनात् परमेव उत्कलप्रदेशे संस्कृतभाषामेव अनिवार्यरूपेण माध्यमिकस्तरे पाठनं भवति। सामान्यरूपेण संस्कृतविश्वविद्यालयानां सम्पर्के चर्चां कुर्मः। प्रप्रथमं संस्कृतविश्वविद्यालयः भवति 1791 तमवर्षे एव निर्माणम् अभवत्, यस्य नाम आसीत् सम्पूर्णानन्द संस्कृतविश्वविद्यालयः। ततः पूर्वं सर्वकारीयसंस्कृतमहाविद्यालयरूपेण परिचितः आसीत्। वाराणसी उत्तरप्रदेशे एव एतद् विश्वविद्यालयः एव वर्तते। परवर्तीकाले तदानीन्तन डेकान् कॉलेज अथवा पूना संस्कृत कॉलेज निर्माणं जातं 1821 तमवर्षे पुणे मध्ये अस्ति, महाराष्ट्र। इदानीं डीम्ड यूनिवर्सिटी रूपेण अपि परिचितः वर्तते। 1824 तमवर्षे दि संस्कृत कॉलेज एंड यूनिवर्सिटी कोलकाता प्रदेशे निर्माणं जातं। वेस्ट बेंगाल अर्थात् पश्चिमबंगे एतद् वर्तते। 1906 तमवर्षे दि मद्रास् संस्कृत महाविद्यालयस्य निर्माणः जातः, यत् खलु चेन्नई नगरे तमिलनाडु प्रदेशे वर्तते। 1961 तमवर्षे अर्थात् स्वाधीनतायाः परं कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयः दरभंगा इति स्थाने वर्तते, बिहार प्रदेशे। बहु महान् विश्वविद्यालयः एव अस्ति, प्रसिद्ध विश्वविद्यालयः इदानीमपि। परवर्तीकाले 1962 तमवर्षे एव नेशनल संस्कृत यूनिवर्सिटी तिरुपति मध्ये एव एतस्य निर्माणं जातम्, आन्ध्रप्रदेश। इदानीम् एतत् सेंट्रल संस्कृत यूनिवर्सिटी रूपेण एव परिचितः अस्ति। परवर्तीकाले श्री लाल बहादुर शास्त्री नेशनल संस्कृत यूनिवर्सिटी न्यू दिल्ली मध्ये अस्ति।
1962 तमे वर्षे अपि एतदपि निर्माणं जातं। तथैव सेण्ट्रल् संस्कृत यूनिवर्सिटी परवर्ती समये 1970 तमवर्षे एव निर्माणं जातं, यत् खलु न्यू दिल्ली मध्ये अस्ति। इदानीम् एतदपि सेण्ट्रल् विश्वविद्यालयः अर्थात् केन्द्रीय विश्वविद्यालयरूपेण अपि परिचितः वर्तते। सेण्ट्रल् संस्कृत विश्वविद्यालयः अर्थात् केन्द्रीय संस्कृत विश्वविद्यालयः न्यू दिल्ली। भारते यत्र यत्र खलु महाविद्यालयाः आसन् तेषां कश्चन एव मुख्यालयः वर्तते। परवर्ती समय पश्यन्तु 1981 तमवर्षे श्री जगन्नाथ विश्वविद्यालय, यत् खलु पुर्यामेव अस्ति, प्रदेशः उत्कलप्रदेशः एव। श्री शंकराचार्य यूनिवर्सिटी श्री शंकराचार्य विश्वविद्यालय कल्हाडी केरलमध्ये एव वर्तते। परवर्ती काले 1997 तमवर्षे कविकुलगुरु कालिदास संस्कृत विश्वविद्यालय रामटेक नागपुर महाराष्ट्रे वर्तते। पुनश्च 2001 तमवर्षे जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयः जयपुर मध्ये अस्ति। उत्तराखंड संस्कृत विश्वविद्यालय हरिद्वार मध्ये अस्ति, 2005 तमवर्षे निर्माणं जातं। तथैव सोमनाथ विश्वविद्यालयः सोमनाथ गुजरात प्रदेशे 2005 तमवर्षे निर्माणं जातं। श्री वेंकटेश्वर वैदिक विश्वविद्यालयः तिरुमाला तिरुपति 2006 तमवर्षे तस्य निर्माणं जातं, आन्ध्रप्रदेशे एव वर्तते। तथैव महर्षि पाणिनि संस्कृत एवं वैदिक विश्वविद्यालय उज्जयिनी मध्यप्रदेशे वर्तते। 2011 तमवर्षे कर्नाटक संस्कृत विश्वविद्यालय बेंगलुरु कर्नाटके एव वर्तते। तथैव कुमारवर्मा संस्कृत विश्वविद्यालय पुनश्च विश्वविद्यालयः आसाम मध्ये वर्तते। पुनश्च महर्षि वाल्मीकि संस्कृत विश्वविद्यालयः हरियाणा विश्वविद्यालयः वर्तते, हरियाणा प्रदेशे वर्तते। 2018 तमवर्षे तस्य निर्माणं जातं। तथैव इतोपि केचन खलु सन्ति। 1959 तमवर्षे त्रिभुवन संस्कृत विश्वविद्यालय काठमांडू नेपाल प्रदेशे नेपाल देशे अपि वर्तते। महर्षि महेश योगी वैदिक विश्वविद्यालयः जावलीपुरम मध्य प्रदेशे वर्तते। 2002 तमवर्षे अर्थात् देव संस्कृत विश्वविद्यालय हरिद्वारम उत्तराखंड प्रदेशे वर्तते। श्री चंद्रशेखर आनंद सरस्वती संस्कृत विश्वविद्यालय कांचीपुरम तमिलनाडु एतदपि 1993 तमे वर्षे अपि एतस्य निर्माणमपि सञ्जातः। इदानीं केचन प्रश्नानां विषये चर्चां कुर्मः। प्रथमप्रश्नः अस्ति निम्नोक्तेषु माध्यमिकस्तरेषु संस्कृतशिक्षणस्य उद्देश्यं न भवति। अथवा ये प्रश्नाः सन्ति विकल्पाः सन्ति, तेषु कः माध्यमिकस्तरे संस्कृतशिक्षणस्य उद्देश्यं न भवति। संस्कृतभाषां प्रति अभिरुचि उत्पादनं, श्लोकानां वाक्यानां च पठने स्पष्ट उच्चारणे कौशलसम्पादनं, संस्कृतभाषायाः सरलकठिनश्लोकानां गति यति लयपठने दक्षतोत्पादनं, पंचतन्त्रहितोपदेशं प्रति आग्रहसृष्टि। यदि सम्यक् उत्तरं यदि पश्यामः तर्हि अत्र सम्यक् उत्तरं भवति चतुर्थविकल्पः। अर्थात् पंचतन्त्रहितोपदेश इत्यादि कथा कुत्र श्रावणीयाः? प्राथमिकस्तरे श्रावणीयाः। माध्यमिकस्तरे एताः कथा कथं ते पठिष्यन्ति तदेव तेषां कृते वक्तव्या एव। प्राथमिकस्तरे केवलं पंचतन्त्रहितोपदेशकथा तेषां कृते श्रावणीयाः एव। अतः सम्यक् उत्तरम् अत्र भवति चतुर्थविकल्पः एव। सदाशिवपरिसरे संस्कृतशिक्षकप्रशिक्षण कदा आरभ्य अभवत्? कथा आरम्भः अभवत् एव, आरभ्य इति अभवत्, कथा आरम्भः अभवत् इति भवति। 2011, 1980, 1981, 1982 तमवर्षे। यदि सम्यक् उत्तरं यदि जानन्ति तर्हि भवन्तः अत्र वक्तुम् अर्हन्ति अपि। अत्र सम्यक् उत्तरं भवति 1980 तमवर्षे एव शिक्षाशास्त्रविभागः एकवर्षात्मक कश्चन डिप्लोमा कोर्स् एव आसीत् तदानीन्तनकाले। अतः अत्र सम्यक् उत्तरं भवति 1980 तमवर्षे एव सदाशिवपरिसरे संस्कृतशिक्षकप्रशिक्षणस्य प्रारम्भः अभवत् एव। परवर्ती प्रश्नः अस्ति जगन्नाथ विश्वविद्यालय निर्माणं कदा अभवत्? उत्कलस्य एव कश्चन एकः संस्कृतविश्वविद्यालयः वर्तते, जगन्नाथ संस्कृतविश्वविद्यालय कदा निर्माणम् अभवत् एव? 2011, 1980, 1981, 1982 तमवर्षे। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति 1981 तमवर्षे। एतस्य निर्माणस्य लक्ष्यं किम् आसीत्? अर्थात् तदा उत्कलप्रदेशे प्रायतः 250तः अधिकविश्वविद्यालयाः अपि आसन्। संस्कृतविश्वविद्यालये महाविद्यालयाः आसन्, यत्र +2 पुनश्च +3 मध्ये अनेकाः छात्राः पठन्तः आसन्। 250 कालेजेस् आसीत् एव। चिन्तयन्तु, केवलं संस्कृतस्य एव, यत् खलु टोल् रूपेण आसीत्, तत्र संस्कृतं प्रथम उपशास्त्री पुनश्च शास्त्री विषयं स्वीकृत्य तत्र छात्राः पठन्तः आसन्, प्रायतः 250तः अधिकाधिकमहाविद्यालयाः। अतः तेषां रक्षणावेक्षणं पुनश्च तत्र नियुक्ति इत्यादि सर्वं दृष्ट्वा एव तत्र
परवर्ती काले संस्कृत विश्वविद्यालय अर्थात निर्माणं जातः जगन्नाथ संस्कृत विश्वविद्यालयस्य एव। इदानीं बहवः महाविद्यालयः रिक्तः जातः अर्थात् तत्र पिधानम् अभवत्। इदानीं केवलं 91 अधिक महाविद्यालयः संस्कृतस्य एव तत्र जगन्नाथ विश्वविद्यालयस्य अधीने सन्ति। परवर्ती प्रश्नः अस्ति, उत्कलप्रदेशे षष्ठीकक्षातः संस्कृतशिक्षणं कदा आरभ्य अभवत्? चत्वारः विकल्पाः सन्ति, 2011, 2010, 2012 किमपि न। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति 2010 तः एव षष्ठीकक्षातः संस्कृतशिक्षणस्य आरम्भः भवति। परवर्ती समये 2011 तमे वर्षे ये खलु षष्ठी मध्ये पठितवन्तः सप्तमीकक्षायाः छात्राणां कृते पुनश्च 2011 तः एव संस्कृतविषयस्य प्रारम्भं भवति। जगन्नाथ संस्कृत विश्वविद्यालये संस्कृतप्रशिक्षण कदा आरभ्य भवति? 2011, 2012, पुनश्च 2010, पुनश्च 2013। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति 2012 तमे वर्षे। यतोहि 2010 तमे वर्षे किं भवति, शिक्षकाणां षष्ठीकक्षातः संस्कृतं भवति। 2011 तमे वर्षे सप्तमीकक्षाणां कक्षायाः छात्राणां कृते संस्कृतविषयं भवति। परवर्ती समये सर्वकारः पश्यति विद्यालये तु वयं संस्कृतं दत्तवन्तः, किन्तु विद्यालयस्तरे यदि संस्कृतं पाठनाय ये खलु शिक्षकस्य आवश्यकता अस्ति तदिदानीं न सन्ति। अतः जगन्नाथविश्वविद्यालये शिक्षाशास्त्रविभागस्य प्रारम्भं तस्मिन् काले करोति एव। षष्ठश्रेणी संस्कृतपुस्तकस्य नाम किम् अस्ति? भाषासौरभं, संस्कृतवल्लरी, भाषाकौशलं, भाषाकलिका। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। अत्यन्तः सरलः प्रश्नः एव अद्यतन आसन् एव। सम्यक् उत्तरम् अत्र भवति भाषाकलिका। भाषाकलिका प्रथमः भागः एव। षष्ठश्रेणीछात्राणां कृते एव संस्कृतपुस्तकं भवति। पुनश्च सप्तमश्रेणीछात्राणां कृते पुस्तकं भवति भाषाकलिका द्वितीयभागः। भाषासौरभं भवति अष्टमश्रेणीछात्राणां कृते। संस्कृतवल्लरी इति पुस्तकं भवति नवमश्रेणीछात्राणां कृते एव। मित्राणि, अद्यतन एतत् कश्चन अत्यन्तं महत्त्वपूर्णं सत्रम् आसीत्। आशा करोमि भवन्तः अपि सकुशलम् एतत् सर्वं चर्चासत्रे भागं गृहीतवन्तः इति। पुनः मिलामः मित्राणि। जयतु भारतं, वन्दतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।